श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानाञ्ज्ञानमुत्तमम् यज्ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः परं भूय परं रमेले अनुस्वार कंसदल्यर्धमा परं भूयः प्रवक्ष्यामि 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 अल प्रवक्ष्यामि इदु मी अक्षर ह्रस्व ಮೀ ದೀರ್ಘ ಹೇಳ್ಬಾರ್ದು ಪರಂಭೂಯ ಪ್ರವಕ್ಷ್ಯಾ ಜ್ಞಾನಮುತ್ತಮ ಜ್ಞಾನ ನಾ ಮೇಲೆ ಅನುಸ್ವಾರ ಕಂಸದಲ್ಲಿ ಚ ಛ ಝ ನಂತರ ಅಕ್ಷರ ಇಲ್ಲಿ ಜ್ಞ ಜ್ಞಾನ ಜ್ಞಾನ ಜ್ಞಾನಮುತ್ತಮ ಯ್ ಜ್ಞಾ ಇಲ್ಲಿ ಜರ್ಧ ಜ್ಞಾ ಯಜ್ ಜ್ಞಾಪ ಮುನೆಯೇ ಪರೋ ಗಿ ಇಲ್ಲಿ ಮೂರು ಅಕ್ಷರ ಹಸ್ವ ಸಿಮಿ ಅಲ್ಲ ಸಿ ಶ್ಲೋಕ ಹೇಳುವ श्रीभगवानुवाच परम् भूयः प्रवक्ष्यामि ज्ञानानाञ्ज्ञानमुत्तमम् यज्ज्ञात्वामुनयः सर्वे परां सिद्धिमितो गताः परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च इदं ज्ञान इदम् इद अक्षरद मेल अनुस्वार कंसदली ज्ञ नन्तर वन्द अक्षर च वर्गदक्षर ज्ञ इदं ज्ञानमुपाश्रित्य ಮುಪಾಶ್ರಿತ್ಯ ಮಮ ಸಾಧರ್ಮ್ಯ ಸಾಧರ್ಮ್ಯ ಸಾಧರ್ಮ ಅಲ್ಲ ಸಾಧರ್ಮ್ಯ ಮಮ ಸಾಧರ್ಮ್ಯ ಮಾಗತಾ ತಾಹ ಇಲ್ಲಿ ತಾ ಅಕ್ಷರ ದೀರ್ಘ ಇದೆ ಅದರಿಂದ ಅದನ್ನು ವಿಸರ್ಗ ಕೂಡ ದೀರ್ಘ ಹೇಳಬೇಕು ತಾಹ ಮಮ ಸಾಧರ್ಮ್ಯ ಮಾಗತಾ ಸರ್ಗೆಪಿನೋಪಜಾಯಂತೆ ಪಿ ನೋಪಜಾಯಂತೆ ಪಿ ಅವಗ್ರಹ ಇದೆ ಗೆ ಆದ್ಮೇಲೆ ಸರ್ಗೇಪಿ ನೋಪಜಾಯಂತೆ ಇಲ್ಲಿ ಪಿ ಅಕ್ಷರ ರಸ್ವ ಇದೆ ಅದರಿಂದ ನೋಪಜಾಯಂತೆ ಶಬ್ದವನ್ನು ಜೊತೆಗೆ ತೆಗೆದುಕೊಳ್ಬೇಕು ಸರ್ಗೆ ಪಿ ನೋಪಜಾಯಂತೆ ಸರ್ಗೆಪಿ ಸರ್ಗೆಪಿನೋಪಜಾಯಂತೆ ನೋಪಜಾಯಂತೆ नोपजायन्ते प्रलयेन व्यथन्तिच प्रलये इलि प्रलये ಅಲ್ಲ ಪ್ರಲಯೇ ಪ್ರಲಯೇನ ವ್ಯಥಂತಿಚ ನಮೇ ಲಾಗತ ಇದೆ ನಂತರ ಬಂದ ರಕ್ಷ ಬ ಮತ್ತು ಯ ಪ್ರಲಯೇನ ವ್ಯಥಂತಿಚ ಶ್ಲೋಕ ಹೇಳುವ इदं ज्ञानमुपाश्रित्य इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागताः मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते सर्गेऽपि नोपजायन्ते प्रलयेन न व्यथन्ति च प्रलये व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भन् दधाम्यहम् सम्भवः सर्वभूतानाम् ततो भवति भारत मम योनिर् योनि नीलिहस्व योधिर्ग मम महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं तस्मिन् न अर्द तस्मिन् गर्भन् कंसदलि अर्द तस्मिन् गर्भं दधाम्यहं धा धा इलि महाप्राण दधाम्यहम् सम्भव सर्व सम्भव स मेले आघात सम्भव सर्वभूतानान् भूतानान् भूदीर्घ ततो भवति भारत ततो भवति भवति इति इह भारत शब्द जते ततो भवति भारत श्लोक हेण मम यो निर्महद् मम यो निर्मह तस्मिन् गर्भं दधाम्यहम् तस्मिन् गर्भं दधाम्यहम् सम्भवस् सर्वभूतानाम् सम्भवः सर्वभूतानाम् ततो भवति भारत ततो भवति भारत